अथ त्रयस्त्रिंशोऽध्यायः श्रीशुक उवाच इत्थं भगवतो गोप्यः श्रुत्वा वाचः सुपेशलाः जहुर्विरहजं तापं तदङ्गोपचिताशिषः तत्रारवत गोविन्दो रासक्रीडामनुब्रदैः स्त्रीरत्नैरन्वितः प्रीतै रन्योन्याबद्धबाहुभिः रासोत्सवः सम्प्रवृत्तो गोपीमण्डलमण्डितः योगेश्वरेण कृष्णेन तासां मध्ये द्वयोर्द्वयोः प्रविष्टेन गृहीतानां कण्ठे स्वनिकटं स्त्रियः यं मन्येरन्नभस्तावद् विमानशतशङ्कुलम् दिवौकसां सदाराणा मौत्सुक्यापहृतात्मनाम् ततो दुन्दुभयो नेदुर् निपेतुः पुष्पवृष्टयः जगुर्गन्धर्वपतयः सस्त्रीकास्तद्यशोमलम् वलयानां नूपुराणां किङ्किणीनां च योषिताम् सप्रियाणामभूच्छब्द स्तुमुलो रासमण्डले तत्रातिशुशुभे ताभिर्भगवान् देवकीसुतः मध्ये मणीनां हैमानां महामरकतो यथा पादन्यासैर्भुजविधुतिभिः सस्मितैर्भ्रूविलासैर् भज्यन्मध्यैश्चलकुचपटैः कुण्डलैर्गण्डलोलैः स्विद्यन्मुख्यः कवररशना ग्रन्थयः कृष्णवध्वो गायन्त्यस्तं तडिद इवता मेघचक्रे विरेयुः उच्चैर्जगुर्नृत्यमाना रक्तकण्ठ्योरतिप्रियाः कृष्णाभिमर्षमुदिता यद्गीतेनेदमावृतम् काचित् समं मुकुन्देन स्वरजातीरमिश्रिताः उन्निन्ये पूजिता तेन प्रियता साधु साध्विती तदेव ध्रुवमुन्निन्ये तस्यै मानं च बहुधात् काचिद् रासपरिश्रान्ता पार्श्वस्थस्य गदाभृतः जग्राह बाहुना स्कन्धं श्लथद्वलयमल्लिका तत्रैकां सङ्गतं बाहुं कृष्णस्योत्पलसौरभम् चन्दनालिप्तमाघ्राय हृष्टरोमाचुचुम्बः कस्याश्चिन्नाट्यभिक्षिप्त कुण्डलत्विषमण्डितम् गण्डं गण्डे सन्दधत्या अदात्ताम्बूलचर्बितम् नृत्यन्ती गायती काचित् कूजन्नूपुरमेखला पार्श्वस्थाच्युतहस्ताब्जम् श्रान्ताधात्स्तनयोः शिवम् गोप्यो लब्ध्वाच्युतम् कान्तम् श्रियैकान्तवल्लभम् गृहीतकण्ठ्यस्तद्दोर्भ्याम् गायन्त्यस्तम् विजर्हिरे कर्णोत्पलालकबिटङ्ककपोलधर्म वक्त्रश्रियोबलयनूपुरघोषवाद्यैः
गोप्यः समं भगवता ननृतुः स्वकेश स्त्रस्तस्रजो भ्रमरगायक रासगोष्ठ्याम् एवं परिष्वङ्गतराभिमर्ष स्निग्धैक्षणोद्दाम विलासहासैः रेमे रमेशो ब्रजसुन्दरीभिर्यथार्भकः स्वप्रतिबिम्ब बिभ्रमः तदङ्गसङ्ग प्रमुदाकुलेन्द्रियाः केशान्दुकूलं कुचपट्टिकाम्ब नाञ्जः प्रतिव्योढुमलं ब्रजस्त्रियो विस्रस्तमाला भरणाः कुरूद्वह कृष्णविक्रीडितं वीक्ष्य मुमुहुखेचरस्त्रियः कामार्दिताः शशाङ्कश्च सगणो विस्मितो भवत् कृत्वा तावन्तमात्मानं यावतीर्गोपयोषितः रेमे स भगवांस्तावि रात्मा रामोऽपि लीलया तासामतिविहारेण श्रान्तानां वदनानि स प्रामृजत्करुणः प्रेम्णा शन्तमेनाङ्गपाणिना गोप्यः स्फुरत्पुरटकुण्डलकुन्तलत्विड् गण्डश्रिया सुधितहासनिरीक्षणेन मानं दधत्यऋषभस्य जगुः कृतानि पुण्यानि तत्कररुह स्पर्शप्रमोदाः ताभिर्युतः श्रममपोहितुमङ्गसङ्ग धृष्टस्रजः सकुचकुङ्कुमरञ्जितायाः गन्धर्वपालिभिरनुद्रुत आविषद्वाः श्रान्तो गजीभि रिभराडिव भिन्नसेतुः सोम्भस्यलं युवतिभिः परिषिच्यमानः प्रेम्णेक्षितः प्रहसतीभिरितस्ततोऽङ्ग वैमानिकैः कुसुमवर्षिभिरीड्यमानो रेमे स्वयं स्वरतिरत्र गजेन्द्रलीलः ततश्च कृष्णोपवने जलस्थल प्रसूनगन्धानिलजुष्टदिक्तटे चचारभृङ्ग प्रमदागणावृत यथा मदच्युद् द्विरदः करेणुभिः एवं शशाङ्काशुभिराजितानिशाः स सत्यकामोऽनुरताबलागणः शिशेवात्मन्यवरुद्धसौरतः सर्वाः शरत्काव्यकथारसाश्रयाः राजोवाच संस्थापनाय धर्मस्य प्रशमायेतरस्य च अवतीर्णो हि भगवानंशेन जगदीश्वरः स कथं धर्मसेतूनां वक्ता कर्ताभिरक्षिता प्रतीपमाचरद्ब्रह्मन् परदाराभिमर्शनम् आप्तकामो यदुपदिः कृतवान् वै जुगुप्सितम् किमभिप्राय एतं नः संशयं छिन्धि सुब्रत श्रीशुक उवाच धर्मव्यतिक्रमो दृष्ट्या
ईश्वराणां च साहसं तेजीयसां न दोषाय बन्नेः सर्वभुजो यथा नैतत्समाचरेज्जादु मनसापीहनीश्वरः विनश्यत्याचरन्मौढ्याद् यथा रुद्रोब्धिजं विषम् ईश्वराणां वचः सत्यं तथैवाचरितं क्वचित् तेषां यत्स्ववचो युक्तं बुद्धिमांस्तत्समाचरेत् कुशलाचरितेनैषः मिह स्वार्थो न विद्यते विपर्ययेण वानर्थो निरहङ्कारिणां प्रभो किमुताखिलसत्त्वानां तिर्यं मर्त्यदिवौकसाम् ईषितुश्चेषितव्यानां कुशलाकुशलान्वयः यत्पादपङ्कजपरागनिषेवतृप्ता योगप्रभावविधुताखिलकर्मबन्धाः स्वैरं चरन्ति मुनयोऽपि न नह्यमाना स्तस्येच्छयात्तवपुषः कुत एव बन्धः गोपीनां तत्पतीनां च सर्वेषामेव देहिनां योऽन्तश्चरति सोऽध्यक्षः क्रीडनेनेह देहभाक् अनुग्रहाय भूतानां मानुषं देहमास्थितः भजते तादृशी हि क्रीडा याः श्रुत्वा तत्परो भवेत् नासूयन् खलु कृष्णाय मोहितास्तस्य मायया मन्यमानाः स्वपार्श्वस्थान् स्वान् स्वान् दारान् व्रजौकसः ब्रह्मरात्र उपावृत्ते वासुदेवानुमोदिताः अनिच्छन्त्यो ययुर्गोप्यः स्वगृहान् भगवत्प्रियाः विक्रीडितं व्रजवधूभिरिदं च विष्णोः श्रद्धान्वितोऽनुशृणुया दथ वर्णयेद्यः भक्तिं परां भगवति प्रतिलभ्य कामम् हृद्रोगमाश्वपहिनोऽत्यचिरेण धीरः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे रासक्रीडावर्णनं नाम त्रयस्त्रिंशोऽध्यायः।